वायुः शान्तिः, अन्तरिक्ष शान्तिः, पृथिवी शान्तिः, आपः शान्तिः, ऋषः शान्तिः, वनस्पति शान्तिः, सर्वा शान्तिः, शान्तिरेव शान्तिः। शान्तिरेव शान्तिः। ॐ नमः। अथ परं, अथ परं। ॐ भोगापहिष्ठामीर्भवः, ॐ आपहिष्ठामीर्भवः स्थानूर्जधातनम्, ॐ आपहिष्ठामीर्भवः स्थानूर्जधातनम्। महिरणाय चक्षुषे ध्रुवं शिवतमनुषं षष्ट्य भागयति हनः उषात्रियमातरः तस्मारङ्गबाबु यस्योक्षयजन्मथम् आपूतन तथातनः। पापं पापात्मां पापकर्मसम्भवं त्राहिमां विरूपाख्यं सर्वपापहरो हरः, सर्वक्लेशो हरो हरिः, सर्वदुःखो हरो हरिः, सर्वव्याधि हरो हरिः। ॐ तदनस्य महापुण्यं पवित्रपापनाशनं आपदाहरति नित्यं लक्ष्मीर्वसति सर्वदा। लगन छत्री मुण्डे बाहुलगाम। ॐ चन्दनस्य महापुण्यं पवित्रपापनाशनं आपदाहरति नित्यं लक्ष्मीर्वसति सर्वदा। हात धोइदे, धुइदे সেটা। ॐ अस्य श्रीः बटुकमन्त्रस्य, ॐ अस्य श्रीः बटुकमन्त्रस्य ब्रह्मा ऋषिः गायछन्दः बटुर्ब्रह्मा विष्णु महेश्वरो देवता निम्मी सुगोत्रस्य श्रीमान् तुनागण मिथुन कुमार दासः तस्य भार्यां तुलसीदास्यां तस्य स तत्र तस्य पितृ विद्याधर विद्याधर दास तस्य पितृ विद्याधर दास तस्य मातृ छायादास्यां तस्य सपरिवार सकुटुम्बस्य अक्षयजनानां इह जन्म जन्मान्तरे सर्वपापक्षयपूर्वकम् आयु आरोग्य परमाप्राप्त्यर्थं भगवान् श्री भगवती श्री मङ्गलादेव्यापीधैः प्रासाद निर्माणार्थी पूजा कर्मणि हस्ते बटुग्रहणे विनियोगः, हस्ते बटुग्रहणे विनियोगः। नमस्कार करे। ॐ अतसी कुसुम श्यामौ पद्माख्यं कृतवाससौ कदम्बमालिनौ कृष्णौ ध्यायतां त्वं ब्रह्मान् त्वं विष्णु त्वमेव परमेश्वर त्वमेव परमात्मा बटु सर्वान् तदि नमः। ॐ श्रीं ह्रीं क्लीं बटुकाय नमः। ॐ अस्य श्रीमन्त्रस्य प्रजापति ऋषिः गायछन्दसि वासुदेवो देवता मण्डपे सप्तसपने विनियोगः। ॐ पातालसिंहमन्त्रस्य नारद ऋषिः अतुल छन्दः नृसिंहो देवता सप्तपने विनियोगः। ॐ नमो भगवत सिंहाय प्रतिभूत सूर्यकोटिसम तेजसे वज्रद्रष्टाय सटाय क्षुहीथ दुन्धुविद्रघोषणाय यैः भगवान् नरसिंहरूप पुरुष परात्पर ब्रह्म सत्येन सुर विजृम्भ विजृम्भ आक्रम आक्रम गर्ज गर्ज मुञ्च मुञ्च सिंहनादान् विद्रावय विद्रावय आविशया आविशया स्वतन्त्ररूपाणि स्वतन्त्रजातिश्च हन हन छिन्दी छिन्दी संक्षिव संक्षिव दर दर धारय धारयं स्फोट स्फोट स्फोटय स्फोटयं जापसङ्घासबन्धपञ्जरेण परिवार पाताल परिवार परिवारय सुरलोको हृदय सुरलोको निवासिनां हृदयान्याकर्षय कर्षयं शीघ्रं दह दह पच्छ पच्छ मत्थ मत्थं गृह्ण गृह्ण सुशस्य समागताः आसुरीभ्यः फट् सिंहा मां भगवान् सर्वरूप सर्वरूप पापीभ्यः रक्ष हुं फट् नमस्तु ते। ॐ क्ष्यूं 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 ॐ क्ष्यूं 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 ॐ क्ष्यूं सिंहाय नमः, ॐ क्ष्यूं सिंहाय नमः, ॐ क्ष्यूं सिंहाय नमः। उग्रवीरं महाविष्णु बृहन्तं सर्वतोमुखं नमः। श्री गणेश ध्यान करसं विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रीयज्ञविभूषिताय गौरीसुतगणनाथ नमो नमस्ते। गणनाथं भूतगणाधिसेवितं कपितम्बो फलचारुभक्ष्य उमासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं। नमो गणेश विघ्नेश गिरिजाननं प्रभो मम विघ्न विनाशाय गणाधिपतये नमः। जगन्नाथ स्मरण करिदे उद्यत नीरद नील सुंदर तनु पूर्णेन्दु बिम्बाननं राजीवो तलपत्र तत्र चारु जुगलं कारुण्यं विष्णु ସାଧଚନ୍ଦ୍ର ବନ୍ଦ କରି ଗୋଟେ 5 श्रीवत्साङ्गमुदारकौस्तुभधरं वन्दे मुनीन्द्रैः स्तुतं नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। ॐ श्री अग्निपञ्चाक्षरमन्त्रस्य कौशवीरवाङ्गिऋषिः देवी गायछन्दः श्रीदीपाग्निदेवता दीपाग्निपूजने विनियोगः। ॐ अग्नये नमः। ॐ अग्नये नमः। ध्यानं सर्वलखलवर्णतामुकुलमण्डितं शुद्धतामि कलाभासं स्मिताश्रमधुरान्धरं पीताम्बरपरिधानं दिव्यभूषणभूषितं चन्दनगुरुकर्पूरीष्टविभूषितं सीतपद्माश्रितं शान्तं विशारुढोसुतमं शोभितं रामौलिमुज्ज्वलं धारङ्कणये चतुःशृङ्गव्यसंग शतदेशविराजितं सप्तशतशतशृङ्ग श्रीपादमहिलां च सर्वकामासिद्धिदं सादक्षिणभागे वामभागे स्वधा तथा विभ्रान्तं लक्ष्यशक्तिमानं शुभं श्रुतं सोमरव्यनपात्रसबृहन्तं आत्माभिमुखमासीनो ध्यायेदेव हुतासनं। ॐ दीपाग्नये नमः। माबाह्याय मत्रागच्छ इहागत्य तिष्ठ गुण्हित आवाहन संस्थापन सन्निधैन्द्र सकले अवगुण्ठनं गङ्गा महामृयां च परमगणानि। ॐ दीपाग्नये गन्धो नमः। ॐ दीपाग्नये गन्धो नमः। ॐ दीपाग्नये पुष्पाणि भूषण दीपाग्नये पुष्पाणि भूषण दीपाग्नये धूपः स्वाहा दीपः स्वाहा आत्ममन्दिरं स्वधा दैवीस्थानं कुर्याते मुलीन वीक्षणं मुलीन वीक्षणं मुलीन वीक्षणं रूक्षणं तारवगुण्ठनं धेनुजामृतं च महामृतयं च परमगणानि। ॐ धर्मादिभ्यो नमः। ॐ भूर्भुवः स्वः अग्निरुतं कुरुतधे अव्यम्पाभृते। ॐ पूजातौ सुजनं खलु व्रतविधानौ माङ्गल्यकृत्यं तथा प्रज्वाल्य प्रथते समस्तकुशलं सस्तूयमानं मुद्दाम् आश्रबाहु प्रथते हविभुजरूपै ज सर्वदा साग्रहं तं दीपं प्रणमामि बहितकरं सर्वार्थसिद्धिप्रदं। ॐ दीपाग्नये पूजा सन्तोषमनोभः नमस्कार करे। ॐ भो दीप देवोर्पस्पं कर्म साखी अविघ्न क्रोध यावत् कर्मं समाप्ति स्यात् आवकं सुस्थिरभवः। ॐ स्थां स्थिं स्थिरोद्भवः गृह्णीतं आवाहन संस्थापन सन्निधनिरोधन सकलीकरणम् अवगुण्ठन धेनुद्रां महामृतयं च परमगणानि। ॐ ह्रीं क्रीं दुर्गामाधवाभ्यां आसनं नमः। ॐ ह्रीं दुर्गामाधवाभ्यां पादासनं नमः। ॐ ह्रीं क्रीं दुर्गामाधवाभ्यां अर्घ्यं स्वाहा। ॐ ह्रीं दुर्गामाधवाभ्यां गन्धो नमः। ॐ ह्रीं क्रीं दुर्गामाधवाभ्यां पुष्पाणि भूषण। ॐ ह्रीं क्रीं दुर्गामाधवाभ्यां धूपः स्वाहा दीपः स्वाहा वृन्दे आसमनीयं स्वाहा नैवेद्यसंस्कारं कुर्यात् मुलेन वीक्षणं प्रोक्षणं ताडवगुण्ठनं धेनुजामृतं च महामृतयं च परमगणानि धर्मादिभ्यो नमः। ॐ ह्रीं क्लीं दुर्गामाधवाभ्यां ॐ ह्रीं क्लीं दुर्गामाधवाभ्यां ॐ ह्रीं क्लीं दुर्गामाधवाभ्यां मुखाम्बुजमृतात्मनित्यं स्वाहा वृन्दे अमृतप्रस्तरणमसि स्वाहा। ॐ प्राणाय स्वाहा पानो व्यानुदान समानाय स्वाहा आत्मन्यं स्वधां दं सिंहारूढा सदुर्गां सकलगुणदूतां सेवितां देववृन्दैः भीमां घोराष्टभाषां भयवरगदा मुण्डमालां वहन्ति हरितपद्मासनस्थां सुहरितवसना भूषणं वैजयन्त्यां काल्या शाक्यं श्रीविष्णुं स्वहृदय कमले सन्ततं चिन्तयामि। चतुर्भुज महाबाहु गरुडो परिसस्थितं दुर्गायां सहितये माधव गृहन्तो कुसुमाञ्जलिं ह्रीं कामाभ्यां या सन्तोषमरुहं। ହଉଛି କେତେ ମିନିଟ୍ ହେଲା? 10 ମିନିଟ୍। ଏଇଟା କେତେଟା ଭିଡ଼ିଓ କଲୁଣି ଏବେ? ଗୋଟାକରେ। ଏଇ ସେଇଟା ଏକା ବି ଫାଷ୍ଟରୁ। ବନ୍ଦ କରି କରି କରିଛି। ସବୁ ଯାକ କଲେ ହବ କିରେ? ଓହୋ, କଟେଇ କଟେଇକିରି ଗୋଟେ ଏକା ଚାଲିଛି ଏମିତି। କଟେଇ ଗଲୁ, କୋଉଟା କଟୁ? କଟୁନି, ବନ୍ଦ କରିଛି, ଆଉ ଥରେ ଆଉ ଚାଲୁ କରିଛି। ଓହୋ। ଆମର ଗୋଟେ ହବ ଗୋଟେ 20 ମିନିଟ୍, 50 ମିନିଟ୍। ଚାଲୁ ଅଛି ତ ଏବେ? ଓಂ ଯାଉ ଶୋଧି ପୂର୍ବା ଜାତା ଦେବୀ ପୁରା ମନଭ୍ରାତୁମ ସତୁಂ ଚ ତୌନ ପର୍ଣ୍ଣାୟ ଚ ପର୍ଣ୍ଣ ସଦାୟ ଚ ସଦ୍ଗୁରୁମାଣାୟ ଚ ବିଘ୍ନତି ଚ। ଘଡ଼ି ପୁରା ଏখানে ସେখানে ଗାଇବାକୁ ଯିବାକୁ ପଡ଼ିବ। ଘଡ଼ି ହେଲେ ପୁରା ଗାଇବାକୁ ଯିବାକୁ ପଡ଼ିବ। द्वितीय पृष्ठां करीषिणीम् ईश्वरीं सर्वभूतानां तामि बहु ॐ सिन्धुरिव प्राध्वनिषु घनानासु वादपतियन्ति जिह्वां घृतस्य धाराम् अरुषूनभासि काष्ठाभिर्विन्नमानः। ॐ श्रियश्चति लक्ष्मीश पत्न्या अहोरात्रे पार्श्वक्षत्रमसुनिदातौ विष्णुनिशां महिषाणः सर्वलोकं महिषाणः। ॐ बदरी कण्टकेकारी मम शत्रुक्षयङ्करी बदरी वर्धते नित्यम् आयु प्रज्ञासु बलः। ॐ कणकण्डा प्रवहन्ति पुरुष पुरुषेश्वरी हे बाद्रपतो सहस्रेण सतेन च। ॐ अलङ्गणमसि भूय अलङ्गणमे भूयात्। नमस्कार। कलशस्य मुखे रुद्र कण्ठे विष्णु प्रकीर्तिदा आदोश्चैव स्थितो ब्रह्मा मध्ये मातृगणास्पदां पक्षो च सागरः त्वपिता च मेदिनी उदरी सर्वतीर्थपर्जयते। ॐ स्थां स्त्रीं स्थिरोद्धवं ॐ गणनां त्वां गणपतिं हवामहे प्रियणां त्वां प्रियपतिं हवामहे निधीनां त्रागच्छम्। ॐ आत्मसुरसा वर्तमानो निभिसङ्गमृतमृतञ्जान् हिरण्मयेन सवितरथेन देवजातिभुवनानि पश्यन् इन्द्रदिगपाळिभ्यो नमः। दिगपाळानुवाह्यामि दिगपाळाः प्रागच्छत। ॐ ततारमिन्द्रभीतारमिन्द्रं हवे हवे सुहवं सुरमिन्द्रं भयामि शक्रं बृहदिन्द्रं स्वस्ति धतेन्द्रः। इन्द्रदिगपाळिभ्यो नमः। दिगपाळानुवाह्यामि दिगपाळाः प्रागच्छत। ददाग्रामे ददारण्ये दतिसदिन्द्रे दशक्रोन्दमयमुजामि ग्रामदेवताय नमः। ग्रामदेवता वाह्यामि ग्रामदेवते अत्रागच्छ इहागच्छ इह कृष्णगृह्णीत आवाहन संस्थापन सन्निध्यान सन्निरोधन सकलीकरण अवगुण्ठन धीन्द्रामृतं च महामृयां च परमगुणानि। ॐ भूर्भस्व गणपत्यादि आवाहितव्यागम् आसनं पादासनं नमः। ॐ गणपतये अर्घ्यं स्वाहा वरुणाय अर्घ्यं स्वाहा आदित्यनवग्रहाय अर्घ्यं स्वाहा इन्द्रदिगपाळाय अर्घ्यं स्वाहा ग्रामदेवतायै अर्घ्यं स्वाहा। ॐ भूर्भस्व गणपतये गन्धो नमः वरुणाय गन्धो नमः आदित्यानवग्रहेभ्यो धायभागन्धो नमः इन्द्रदिगपाळेभ्यो धायभागन्धो नमः ग्रामदेवतायै गन्धो नमः। ॐ गणपतये पुष्पाणि बहुषट् ॐ गणपतये पुष्पाणि बहुषट्। ॐ वरुणाय पुष्पाणि बहुषट्। ॐ आदित्यानवग्रहेभ्यो धायभागं पुष्पाणि बहुषट् इन्द्रादिपाळेभ्यो धायभागं पुष्पाणि बहुषट् ग्रामदेवतायै पुष्पाणि बहुषट्। ॐ गणपते धुपति पार्श्वे पुष्पं स्वाहा वरुणाय धुपति पार्श्वे पुष्पं स्वाहा आदित्यानवग्रहेभ्यो धायभागं धुपति पार्श्वे पुष्पं स्वाहा इन्द्रादिपाळेभ्यो धायभागं धुपति पार्श्वे पुष्पं स्वाहा ग्रामदेवताय धुपति पार्श्वे पुष्पं स्वाहा आत्मन्यं स्वधां तथा वैविध्यस्कारं कुर्यात्। मूलेन वीक्षणं प्रोक्षणं ताळवगुण्ठनं धीन्द्रामृतं च महामुद्रयां च परमगुणानि धर्मादिक्षुभ्यो नमः। ॐ भूर्भुवः गणपतये वरुणाय आदित्यानवग्रीभ्यो इन्द्रदिगपाळेभ्यो ग्रामदेवतायै मुखामृधायभागम् अमृतात्मविद्यं स्वाहा वृन्दे प्रस्तणमसि स्वाहा। ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानोदानसमानाय स्वाहा ॐ आत्मन्यं स्वधां धरम् आयुर्देहसु देहि श्रियं देहि त्वमेव च पुत्रं पौत्रं प्रपुत्रं च देहि मे गणनायकं। यस्य लोमनि स्थित्वा मेघा। ସିନ୍ଧୁ ସାଗର ନିମ୍ନଗା କୁକ୍ଷौ ସଂଗତ୍ବାର ତସ୍ମିन् ସୂର୍ଯ୍ୟ ତସ୍ମିन् ତୁୟାନ୍ ତଦେ ନମଃ। ସୂର୍ଯ୍ୟ ସୋମ କାଳଗଜ୍ଞ ଜୀବର୍ଭୁକୁ କିବା ଇତିରୁତି ପ୍ରୟଛନ୍ତୁ ମମାୟୁ ବରଦାଗ୍ରହାम्। ଇନ୍ଦ୍ରାଗ୍ନିୟମ ବୈରୁତ ବରୁଣ ନୀଳ ଧନାଧିପ ଶଙ୍କର ପଦ୍ମଯୋନିଶ୍ଚ ମନ୍ତୁ ମାଂ ପାତୁ ସର୍ବଦା। ସ୍ଥାନେଶ୍ୱରୀ ନମସ୍ତୁଭ୍ୟೋ ରୂପସୌଖ୍ୟ ପ୍ରଦାୟନି ସ୍ଥାନ କାମ ପ୍ରଦୀପଜି ସଦା ମଙ୍ଗଳ କାରିଣୀ। ଭୁବର୍ଭସ୍ୱଗଣପତ୍ୟାଦି ଆବାହିଭାଗं ପୂଜାं ଦୁର୍ବାଶିଷ୍ଟାଣି ବୌଷଧं। ନମସ୍କାର କରି ସର୍ବମଙ୍ଗଳ ମାଙ୍ଗଲ୍ୟେ ଶିବେ ସର୍ବାର୍ଥ ସାଧିକେ ଶରଣ୍ୟେ ତ୍ର୍ୟମ୍ବକେ ଗୌରୀ ନାରାୟଣୀ ନମସ୍ତୁତେ। ଧମ୍ ଓಂ ପୂର୍ଣ୍ଣିୟାଂ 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 ଦେवस्तु विज्ञापयामुच्यतां गोब्राह्मणेभ्यः सुन्त्यग्रागृहाणां शान्तिर्भवतु। निमिषगोत्रस्य श्रीमान् मिथुनदासः तस्य भारतीयां तुलसीदास्यां तस्य सपरिवार सकुटुम्ब सखिलजनानां इह चन्द्रमचन्द्रं करि सर्वपापोक्षयपूर्वकम् आयु आरोग्य परमाप्राप्त्यर्थं धन जन गोपलक्ष्मी चतुर्फलप्राप्त्यर्थं अप्राप्तलक्ष्मी प्राप्त्यर्थं प्राप्तलक्ष्मी चिरकाल संरक्षणार्थं लोके राजद्वारे विजयपूर्वक मनोमांस प्राप्त्यर्थं भगवती मङ्गलादेव्या प्रीतये प्रासाद निर्माण कर्मारम्भ क्रियते। यदा तारा बाराग्रहक्षेत्राणां मम भवन्तु शुभं भवतु शुभं भवतु शुभं भवतु। ताम्रपात्रे ताम्रपात्रे जल तिल मुटुको गुर्वाक्षत तुलसी दलं गुवाണിजु। ओम ताम्रपात्रे ताम्रपात्रे जल तिल मुटुको गुर्वाक्षत तुलसी दलं गृहीत्वा तुलसी दलं गृहीत्वा ओम नमः श्री विष्णु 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 गंगे च जमुनाश्चैव गोदावरी सरस्वती नर्मदी सिन्धु कावेरी जलसिन्धुं कुरु कुरुक्षेत्रे गया गंगा भासी पुष्कराणि च एतानि पूर्णीयतीर्थानि। भगवती मङ्गलादेव्याः पितरे प्रसादनिर्माणसङ्कल्पकभन्त्यहम्। ओम नमः श्री विष्णु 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 शुक्लाम्बरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नप्रशान्तये श्रुतिसकलकल्याणं भाजनं प्रजायते पुरुषोत्तमं जागृत्यं प्रजामि शरणं हरि। शङ्खचक्रगदापाणि दारिका सिन्धुनलयाच्युतं गोविन्दं पुण्डरीकाक्षं रक्ष्यमां शरणाङ्गतः। ओम नमः श्री विष्णु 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 अद्य ब्रह्मद्यहं पूर्णिहत्यादि विशिष्टं प्रदेशे मार्गशिरमासि कृष्णपक्षे अद्य त्रयोदश्यां तिथौ चन्द्रवासरे चित्रानामध्य नक्षत्रे विचारासु श्रीभास्करे कन्यारासु चन्द्रमसि योगशास्त्रनामस्थितेषु भौमादिग्रहयोगलग्नकरणौ तारामूर्तिकाशङ्केषु एवं विधिविशेषण विशिष्टायां पौरणीयायां पौरणीयतिथौ निमिषगोत्र श्रीमान् मिथुनदास भार्यां तुलसीदास्यां तस्य पितृः मातृ भातृ सकलजनानां इह जन्मजन्मान्तरे स्वपापक्षयपूर्वकम् आयु आरोग्य परमाप्राप्त्यर्थं धन जन गोपलक्ष्मी प्राप्त्यर्थं भगवती मङ्गलादेव्या पितरे प्रासाद निर्माण सङ्कल्पकाले पूर्वीय अभिसङ्कल्पिते कर्मणि सिद्धिरस्तु। शुभं भवतु शुभं भवतु शुभं भवतु। तल्पकेते ओं जाग्रतुं दूरं मुदोदैवं तदुसुथे वैते दुरगमां ज्योतिषां ज्योतिरेकं तद् मे मनः शिवसङ्कलमस्तु। गृहपालं गृहरक्षं गृहोपद्रवनाशनं गृहरक्षां कुरु नित्यं वास्तुराजो नमाम्यहं। हे हि भगवान् वास्तु अभिजज्ञ प्रपन्तन्ति गोपूजां गृहाणां देवेशो। आचन्द्र सुखीर्भव आचन्द्र सुखीर्भव आचन्द्र सुखीर्भव। आचन्द्र सुखीर्भव।